ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ಸಾಮಾನ್ಯ ಶುಕ್ರವಾರವಲ್ಲ, ಅತ್ಯಂತ ಶುಭವಾದ ಹರ್ಷಣ ಯೋಗದ ಶುಕ್ರವಾರ. ಈ ಕಾರಣದಿಂದ ಇವತ್ತು ನಾವು ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ಎಲ್ಲೂ ಸಿಗದ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಹರ್ಷ, ಸಮೃದ್ಧಿ ಮತ್ತು ಧನಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ವ್ಯಾಪಾರದಲ್ಲಿ ನಷ್ಟ ಉಂಟಾಗುವುದಿಲ್ಲ. ಯಾವ ಫಲ ಬೇಕೋ ಆ ಫಲ ದೊರೆಯುತ್ತದೆ. ಮಕ್ಕಳಲ್ಲಿ ಸೌಮ್ಯ ಗುಣ ಹುಟ್ಟುತ್ತದೆ. ಮಹಾಪಾಪ ನಾಶವಾಗುತ್ತದೆ. ಧಾನ್ಯ ಮತ್ತು ಧನ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮಹಾಶತ್ರು ನಾಶವಾಗುತ್ತದೆ. ನಷ್ಟದಲ್ಲಿರುವ ವ್ಯಾಪಾರದಲ್ಲೂ ಲಾಭವಾಗುತ್ತದೆ ಮತ್ತು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಹಾಗೂ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ವಿಶೇಷ ಕೃಪೆ ದೊರೆಯುತ್ತದೆ. ಶ್ರೀ ಲಕ್ಷ್ಮೀ ತಾಯಿ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸಬೇಕೆಂದರೆ ಈ ರೀತಿ ನಾವು ಮಾಡಬೇಕು. ಲಕ್ಷ್ಮೀ ತಾಯಿ ಚಂಚಲೆ. ಅವರು ಒಂದೇ ಕಡೆಯಲ್ಲಿ ಜಾಸ್ತಿ ಹೊತ್ತು ನಿಲ್ಲುವುದಿಲ್ಲ. ಮನುಷ್ಯರ ಮನಸ್ಸು ಕೂಡ ಚಂಚಲವಾಗಿರುತ್ತದೆ. ಮನಸ್ಸು ಕೂಡ ಒಂದೇ ಕಡೆ ನಿಲ್ಲುವುದಿಲ್ಲ. ಹಾಗಾಗಿ ಯಾವ ಮನುಷ್ಯ ಮನಸ್ಸನ್ನು ಸ್ಥಿರಗೊಳಿಸುತ್ತಾನೋ ಅವನು ತನ್ನ ಖರ್ಚನ್ನು ಕೂಡ ಸ್ಥಿರಗೊಳಿಸುತ್ತಾನೆ ಮತ್ತು ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ಅಂತಹ ಮನುಷ್ಯರ ಮನೆಯಲ್ಲಿ ಸ್ಥಿರವಾಗಿ ನೆಲೆಸುತ್ತಾರೆ. ಇನ್ನೊಂದು ವಿಷಯ ಅಂದರೆ, ಯಾರ ಮನಸ್ಸು ಸ್ಥಿರವಾಗಿರುತ್ತದೋ ಅಂಥವರಿಗೆ ಬೇರೆಯವರ ಹೋಲಿಕೆಯಲ್ಲಿ ಹೆಚ್ಚು ಶ್ರದ್ಧೆಯಿಂದ ಭಕ್ತಿ ಮಾಡಲಿಕ್ಕಾಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಚೈತ್ರ ಮಾಸದ ನಂತರ ಯಾವ ಮಾಸ ಬರುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ವೈಶಾಖ ಮಾಸ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಿಜಯಲಕ್ಷ್ಮಿ. ವಿಜಯಲಕ್ಷ್ಮಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇವರಲ್ಲಿ ಯಾರು ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಸಹೋದರ? ಎ ಶುಕ್ರಗ್ರಹ ದೇವರು, ಬಿ ಚಂದ್ರದೇವರು, ಸಿ ಇಬ್ಬರು, ಡಿ ಶ್ರೀ ಶಾರದೆ ತಾಯಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः स्तननयन गुलुच्छस्फार पुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्ली कटाक्षान्। अनुकलतनु काण्डालिङ्गनारम्भ शुम्भात् प्रतिदिश भुज शाकश्रीसखानोकहर्धिः। स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखानोकहर्धिः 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 स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखानोकहर्धिः। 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 स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिशभुजशाकश्रीसखानोकहर्धिः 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 स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः। स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखानोकहर्धिः। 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 स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखानोकहर्धिः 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 स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः। स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्। अनुकलतनुकाण्डालिङ्गनारम्भशुम्भात् प्रतिदिश भुजशाकश्रीसखा नोकहर्धिः। स्तननयनगुलुच्छस्फारपुष्पद्विरेफा रचयतु मयि लक्ष्मी कल्पवल्लीकटाक्षान्।